श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अतः प्रथमोऽध्यायः। मैत्रेय उवाच मनोस्तु शतरूपाय तिस्रः कन्याश्च जज्ञिरे आकूतिः देवहूतिश्च प्रसूतिरिति विश्रुताः। आकूतिं रुचये प्रादात् अपि भ्रातृमतीं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिः तस्याम् अजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेन समाधिना। यस्तयो पुरुषः साक्षात् विष्णुः यज्ञस्वरूपधृक् या स्त्री सा दक्षिणाभूतेः अंशभूतानपायिनी। आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणां। तां कामयानां भगवान् उवाहयजुषां पतिः तुष्टायां तोषमापन्नो अजनयद्वादशात्मजान्। तोषः प्रतोषः सन्तोषः भद्रः शान्तिरिडस्पतिः। इद्मत्कविर्विभुस्वन्नः सुदेवो रोचनोद्विषट् तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे। मरीचिमिश्रा ऋषयः यज्ञः सुरगणेश्वरः प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्तॄणाम् अनुवृत्तं तदन्तरं। देवहूतिम् अदात्तात् कर्दमाय आत्मजा मनुः तत्सम्बन्धिश्रुतं प्रायं भवता गदतो मम। दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गः त्रिलोक्यां विततो महान्। या कर्दमसुताः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे। पत्नी मरीचेस्तु कला सुषुवे कर्दमात्मजा कश्यपं पूर्णिमानं च ययोः आपूरितं जगत्। पूर्णिमासूतविरजं विश्वगं च परन्तप देवकुल्यां हरेः पादशौचाद्याभूत्सरिद्धिवः। अत्रेः पत्यनसूयात्रीन् जज्ञे सुयशसः सुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्मसम्भवान्। विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठाः स्थित्युत्पत्यन्त हेतवः किञ्चिच्चिकीर्षवो जाता एतदाख्यायि मे गुरो। मैत्रेय उवाच ब्रह्मणानोदितसृष्टौ अत्रिः ब्रह्मविदां वरः सह पत्न्या ययौ वृक्षं कुलाद्रिं तपसि स्थितः। तस्मिन् प्रसूनस्तबक पलाश अशोककानने वार्भिस्रवद्भिरुद्घुष्टे निर्विन्ध्याया समन्ततः। प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठदेकपादेन निर्द्वन्द्वो अनिलभोजनः। शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमामह्यं प्रयच्छतु इति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैधसाग्निना निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः
अप्सरो मुनिगन्धर्वसिद्धविद्याधरो रगैः वितायमानयशसः तदाश्रमपदं ययुः तत्प्रादुर्भावसंयोगविद्योतितमना मुनिः उत्तिष्ठन् एकपादेन ददर्श विबुदर्शभान् प्रणम्य दण्डवद्भूमौ उपतस्ते अर्हणाञ्जलिः वृषहंस सुपर्णस्थान् स्वै स्वै चिह्नैश्च चिह्नितान् कृपावलोकेन असद् वदनेनोपलम्भितान् तद्रोचिषा प्रतिहते निमील्य मुनिः अक्षिणी चेतस्तत्प्रवणं युञ्जन् अस्तावीत् संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैः मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वः तेभ्यः क एव भवताम इहोपहूतः एको मयेह भगवान् विबुधः प्रधानः चित्तीकृतप्रजननाय कथं नु यूयम् अत्रागताः तनुभृता मनसोऽपि दूरात् ब्रूतः प्रसीदत महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्याहुस्लक्ष्णया वाचा प्रहस्य तं ऋषिं प्रभो देवा ऊचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वै ध्यायति ते वयम् अतास्मदंशभूताः ते आत्मजालोकविसृताः भवितारोङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजिताः तयो सम्यग् दम्पत्योर्मिषतोस्ततः सोमो अभूद्ब्रह्मणांशेन दत्तो विष्णोस्तु योगवित् दुर्वासा शङ्करस्यांशो निबोध अङ्गिरसः प्रजाः श्रद्धा तु अङ्गिरसः पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तथा तत्पुत्रौ अपरावास्तां ख्यातौ स्वारोचिषेन्तरे उतथ्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः पुलस्त्यो जनयत्पत्याम् अगस्त्यं च हविर्भुवि सोऽन्यजन्मनि दद्राग्निः विस्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रीणसूतसती सुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या बालकिल्यानसूयत ऋषीन् 60 ज्वलतो ब्रह्म तेजसा ऊर्जायां जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते 7 ब्रह्मर्षयो मलाः चित्रकेतुस्सुरोचिश्च विरजामित्र एव च उल्बणो वसुभृद्यानो द्युमान् शक्त्यादयो परे चित्तिस्तु अथर्वणः पत्नी लेभे पुत्रं धृतव्रतं
दद्यञ्चम् अश्वशिरसं भृगोर्वंशं निबोध मे। भृगुख्यात्या महाभागः पत्न्या पुत्रानजीजनत् धातारं च विधातारं श्रियं च भगवत्परा आयतिं नियतिं चैव सुते मेरुः तयोरदात् ताभ्यां तयोरभवतां मृकण्डः प्राण एव च। मार्कण्डेयो मृकण्डस्य प्राणाद् वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः त एते मुनयक्षत्तः लोकान् सर्गैः अभावयन् एष कर्दमदौहित्र सन्तानः कथितस्तव शिण्वतः श्रद्धदानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः तस्यां ससर्ज दुहित्रीः षोडशामललोचनाः त्रयोदशादाधर्माय ततैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैका भवच्चिदे श्रद्धा मैत्री दया शान्तिः तुष्टिः पुष्टिः क्रिया उन्नतिः बुद्धिर्मेधा तितिक्षा ह्रेः मूर्तिः धर्मस्य पत्न्यः श्रद्धा सूतशुभं मैत्री प्रसादम् अभयं दया शान्तिः सुखं मुदं तुष्टिः स्मयं पुष्टिरसूयत योगं कियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षा तु क्षेमं ह्रीः प्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिः नरनारायणो ऋषि ययोर्जन्मन्यदो विश्वम् अभ्यनन्दत्सु निर्वृतं मनांसि ककुभो वाताः प्रसेदुः सरितोद्रयः दिव्यवाद्यन्ततूर्यानि पेतुः कुसुमवृष्टयः मुनयः तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्या आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपतस्तुरभिष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदं खे रूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणान् अनुमेयतत्त्वः दृश्यादभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात् भगवन्तौ अभिष्टुतौ लब्धावलोकैर्ययतुः अर्चितो गन्धमादनं ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णो यदुकुरुद्वहौ स्वाह अभिमानिनश्चाग्नेः आत्मजान्त्रीन् अजीजनत् पावकं पवमानं च शुचिं च हुतभोजनं तेभ्योऽग्नयः समभवन् चत्वारिंशच्च पञ्च च तयेव एकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन्नामभिः ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे
निरूप्यन्ते ज्ञयस्तु ते अग्निष्वाता बर्हिषदः सौम्याः पितर आज्यपाः साग्नयो अनग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधार कन्ये द्वे वयुनां धारिणीं स्वधा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवाय अनागसेरुषा अप्रौढैव आत्मना आत्मानम् अजहाद्योगसंयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।